प्रियाय नमः विघ्नहर्त्रे नमः विघ्नहर्त्रे नमः विश्वनेत्रे नमः विराट्पतये नमः श्रीपतये नमः वाग्पतये नमः शृङ्गारिणे नमः आजितवन्दनाय नमः शिवप्रियाय नमः शीघ्रकारिण्ये नमः शाश्वताय नमः पराकरफलोतीताय नमः भक्तनिधये नमः भवगम्याय नमः भवात्मजाय नमः अग्रगामिने नमः मन्त्रकृते नमः स्वामीकरप्रभाय नमः सर्वाय नमः सर्वोपजाय नमः सर्वकर्ते नमः सर्वनेत्रे नमः सर्वसिद्धिप्रदाय नमः पञ्चहस्ताय नमः पार्वतीनन्दनाय नमः नवमे नमः कुमारगुरवे नमः कुमारकुञ्जरासुरवन्दनाय नमः कान्तिमाते नमः श्रुतिमाते नमः कामिनी नमः कवित्वरप्रियाय नमः ब्रह्मचारिणे नमः ब्रह्मरूपिणे नमः महोत्तराय नमः मदोत्कटाय नमः महावीराय नमः मन्त्रिणे नमः मङ्गलस्वराय नमः प्रमदाय नमः केशे नमः यक्षकिन्नरदेवताय नमः गङ्गासुताय नमः गणाधीशाय नमः गम्भीरादिनाथाय नमः वटवे नमः ज्योतिषे नमः अभीष्टवरदायिने नमः मङ्गलप्रदाय नमः अव्यक्तरूपाय नमः पुराणपुरुषाय नमः पूज्ये नमः अग्रगण्याय नमः अग्रपूजाय नमः अपकृतपरक्रमाय नमः सत्यधर्मणे नमः सकायै नमः सारायै नमः सारासंकुलितयै नमः मायेशाय नमः मणिकिङ्करमेकलाय नमः समस्तदेवतमूर्तये नमः सयीष्णवे नमः सततोतीताय नमः विगतकारिण्ये नमः कल्याणगुरवे नमः उन्मदनेशाय नमः समस्तजगधाराय नमः सर्वैश्वर्यप्रदाय नमः विघ्नेश्वराय नमः सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णिकाय नमः लम्बोदराय नमः विकटाय नमः विघ्नराजाय नमः धूम्रकेतवे नमः जनाधिक्षाय नमः चन्द्राय नमः गजाननाय नमः वक्रतुण्डाय नमः दूर्वकर्णाय नमः हेरम्भाय नमः स्कन्दपूर्वजाय नमः स्कन्दाग्रजाय नमः सिद्धिबुद्धिसमेत वरसिद्धिविनायक महास्वामिने नमो नमः नानाविधपरिमल पत्रपुष्पाणि समर्पयामि अष्टोत्तरशतनामावलि पूजानि समर्पयामि अथ గట్టి పట్టుకోవాలి వాడు పడేది కింద आग्रह्य सर्वधीमानां रूपोऽयं मृदुकुञ्चतां दूरज दूरदूरोत्तम् పందని పెట్టు విశేష పందని పెట్టు కొబ్బరి బద్దలు పెట్టు అక్కడనే పెట్టు ఆన్నే పెట్టు కింద పెట్టు మూతలు కింద పెట్టాలి మూతలు పక్కన పెట్టు అన్ని దగ్గర మూత తీసేయాలా అట్లా పెట్టిరా కొబ్బరి పక్కన పెట్టుకున్నాను ఆ ప్లేట్ రాజా
ఇగో ఇదో మీద పెట్టి